सि त्वमेव केवलं हर्तासि त्वमेव सर्वं फलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं रुदं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अव पश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात् अवचोर्वातात् अवाधरातात् अवा सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मय चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः सर्वं जगदिदं जायते सर्वं जगदिदं त्व सर्वं जगदिदं त्वयि नयनेष्यति सर्वं जगदिदं त्वयि वतेति त्वं श्रुताय त्री छन्दः देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे मौत्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्